विनायको विघ्नराजो गौरी पुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्रीपदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरिप्रियः सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चन्दो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजापूरफलासक्तो वरदः शाश्वतः कृती द्विजप्रियो वेतभयो गदीचक्रीक्षु चापधृत श्रीलोय उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नागराजयज्ञोपवीतवान् स्थूलकण्ठः स्वयङ्कर्ता सामघोषप्रियो वरः स्थूलतुण्डोऽग्रणीर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमाननः स्वलावण्यसुधासारजितमन्मथ विग्रहः समस्तजगदाधारो मायामूषकवाहनः पृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवम् नाम्ना विघ्नेश्वरम् विभुम् तुष्टावशङ्करः पुत्रम् त्रिपुरम् हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वारणैर्बिल्वपत्रैः पुष्पैर्वाचन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते।